नमस्काराः। विश्वस्य प्राचीनतमं वाङ्मयं वैदिकवाङ्मयं वर्तते। वेदाङ्गादिसम्बद्धवाङ्मयं सकलमपि वैदिकवाङ्मयम् उच्यते। तस्य वैदिकवाङ्मयस्य ज्ञान, विज्ञान, विद्या, कला, धर्म, संस्कृत्यादिश्च आधारो वेद एव वर्तते। ज्ञानार्थक धातु निष्पन्नस्य वेद शब्दस्यार्थो ज्ञानम् इति। तथाप्ययं शब्दः ज्ञाने ज्ञानप्रतिपादक शब्दराशौ अर्थात् मंत्रराशौ च प्रयुज्यते। अतः इदानीं वेदपदेन मंत्राणां तद्व्याख्यानादिरूप ब्राह्मणग्रन्थानां च बोधो भवति। उक्तञ्च मंत्रब्राह्मणयोर्वेदनामधेयमिति। तत्र मूलमन्त्राणां यत्र संग्रहो वर्तते सा संहिता कथ्यते। व्याख्यानादिकं च यत्र वर्तते तद् ब्राह्मणं कथ्यते। ते च वेदाः चत्वारः सन्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदश्च। तत्र सामान्यतः पद्यात्मको मंत्रः ऋक् कथ्यते, गद्यात्मको मंत्रः यजुः, गेयात्मको मंत्रः सामेति च कथ्यते। एतेषां वेदानाम् अनेकाः शाखाः सन्ति। तत्र महाभाष्यानुसारं ऋग्वेदस्य 21, यजुर्वेदस्य 100, सामवेदस्य 1000, अथर्ववेदस्य 9 शाखाश्च सन्ति। एतेषां वेदानां यावत्यः शाखाः सन्ति तावत् संख्याका एव ब्राह्मण, आरण्यक, उपनिषत्, प्रातिशाख्यादिग्रन्था अप्यासन् इत्यपि श्रूयते। किन्तु दुःखस्यं वार्ता यदेते सर्वे सम्प्रति नोपलभ्यन्ते। तत्र ऋग्वेदस्य 21 शाखासु सम्प्रति शाकल, वाष्कल, आश्वलायन, शांखायन, माण्डुकायनेति 5 नामानि उपलभ्यन्ते। तत्रापि शाकल शाखैव पूर्णरूपेण उपलब्धा प्रसिद्धा च वर्तते। इदानीं शांखायन शाखा अपि प्रकाशिता जाता अस्ति। अस्तु, अस्मिन् पाठे भवन्तः ऋग्वेदस्य प्रथमं सूक्तं पठिष्यन्ति। इदं सूक्तम् अग्निदेवताकं वर्तते। अर्थात् अग्निः देवता यस्य तत् अग्निदेवताकम्। अस्मिन् सूक्ते 9 मंत्राः सन्ति। ते मंत्राः भवद्भिः पठिष्यन्ते। ततः पूर्वं ऋग्वेदस्य परिचयः आवश्यकः। अतः पूर्वं ऋग्वेदस्य परिचयः अस्माभिः समासेन प्रस्तूयते। ऋग्वेदो वेदेषु प्राचीनतमो विशालकायश्च वर्तते। अस्य 21 शाखासु सम्प्रति शाकल, वाष्कल, आश्वलायन, शांखायन, मंडूकायनेति 5 नामानि उपलभ्यन्ते इति अस्माभिः उक्तं। तत्रापि शाकल शाखैव पूर्णरूपेण उपलब्धा प्रसिद्धा च वर्तते इत्यपि उक्तम्। अस्य ऋग्वेदस्य द्वेधा विभागो दृश्यते, अष्टकक्रमेण मण्डलक्रमेण च। अष्टकक्रमानुसारि विभागे सम्पूर्णः वेदः 8 अष्टकेषु विभक्तो वर्तते। प्रत्येकम् अष्टके 8 अध्यायाः सन्ति। अध्याये वर्गा वर्तन्ते, वर्गेषु मंत्राश्च सन्तीति ज्ञेयम्। मण्डलदृष्ट्या विभागे 10 मण्डलेषु एष वेदो विभक्तो दृश्यते। तत्र प्रत्येकं मण्डले अनुवाकाः सन्ति। अनुवाकेषु सूक्तानि सन्ति। सूक्तेषु मंत्राश्च विद्यन्ते इति बोध्यम्। तद्यथा अष्टकक्रमे 8 अष्टकानि, 64 अध्यायाः, षडुत्तर-2,000 संख्याकाः वर्गाश्च सन्ति। मण्डलक्रमे 10 मण्डलानि सन्ति। 85 अनुवाकाः वर्तन्ते। 28 संख्याकानि सूक्तानि सन्ति। एकस्य मन्त्रस्य
चतुर्थांश भाग सहित 80-510 मंत्राश्च सन्ति। इदानीं 52-510 मंत्राः उपलभ्यन्ते। अस्य ऋग्वेदस्य रचनाविषये मतवैविध्यं वर्तते। तत्र परम्परागत विदुषां मते वेदा नित्याः अनादयश्च सन्ति। यथा कालं ऋषयः स्वतपः साधनादिभिः मंत्रान् प्रत्यक्षीकृत्य उपदिष्टवन्तः, अतः अस्मिन् पक्षे कालनिर्णयस्य प्रश्न एव नास्ति। ऐतिहासिकदृष्टिमताम् आधुनिकानां वा विदुषां मते कालविषयको विचारः प्रभूतो जातः। तत्र अनेके भारतीया वैदेशिकाश्च विद्वांसो नानादृष्टिभिः कालनिर्णयाय प्रयत्नं कृतवन्तः, किन्तु तत्रापि निर्णयविषये मतैक्यं न दृश्यते। तद्यथा बालगङ्गाधरतिलकमते अस्य वेदस्य ख्रिस्ताब्दारम्भात् 6,000 वर्षपूर्वं रचना जाता। अविनाशचन्द्रदास मते 25,000 वर्षपूर्वम् अस्य रचना जाता। बलदेवोपाध्याय मते 3,000 वर्षपूर्वम् अस्य वेदस्य रचना जाता। मैक्समूलर मते 1200 वर्षपूर्वम् अस्य रचना जाता। वेबर मते विश्वस्य सर्वप्राचीनरचना एषा वर्तते, किन्तु तिथिः अनिश्चितैव। ब्यूलर मते ख्रिस्ताब्दारम्भात् प्राक् 1500 वर्षेभ्यः आरभ्य 1200 वर्ष यावत् अस्य मध्ये रचनाकालः इति। ह्यूगो विंकलर मते 1400 वर्ष पूर्वम् अस्य ऋग्वेदस्य रचना जाता। मैकडॉनल मते 1300 वर्ष पूर्वम् अस्य रचनाकालः। व्हिटनी मते केगी मते च 200 वर्षतः आरभ्य 1500 वर्षं यावत् मध्ये अस्य ऋग्वेदस्य रचनाकालः। हागमते 2400 वर्षेभ्यः आरभ्य 1400 वर्षेभ्यः पूर्वं मध्ये अस्य रचना जाता। याकूबी मते 3,000 वर्ष पूर्वम् अस्य ऋग्वेदस्य रचना अभूत्। विंटरनिट्ज मते 2500 वर्षेभ्यः आरभ्य 2,000 वर्षतः प्राक् मध्ये अस्य रचना जाता। वस्तुतः सर्वोऽपि एष कालनिर्णयः आनुमानिकः एव वर्तते। अयमेव कालः साधुः इति वक्तुं न शक्यते। केषाञ्चित् विदुषां मते मण्डलानां रचनापि विभिन्नकालेषु जाता। तद्यथा द्वितीयादिसप्तमान्त मण्डलानां रचना पूर्वम् अभवत्, ततः अष्टममण्डलस्य रचना जाता, तदनन्तरं नवमस्य मण्डलस्य रचना अभवत्, ततः परं प्रथमस्य मण्डलस्य रचना जाता, अन्ते दशमस्य मण्डलस्य रचना जाता। एवं क्रमः वर्तते मण्डलरचनायाः। इदानीं प्रचलित समस्त धार्मिक दार्शनिक साहित्यादि संबद्ध विषयाणां बीजम् अस्मिन् वेदे प्राप्यते। समीक्षकैः अस्य सूक्तानां त्रिधा विभागः कृतो वर्तते: धार्मिक सूक्तं, दार्शनिक सूक्तं, धर्मनिरपेक्ष सूक्तं चेति। ऋग्वेदीय देवतासु सूक्तदृष्ट्या इन्द्राग्निसोमाः, कार्यदृष्ट्या इन्द्राग्निवरुणाश्च प्रमुखाः देवताः सन्ति। तत्र एकदेववादो भवतु बहुदेववादो वा सर्वस्यापि वर्णनादिकम् अस्मिन् वेदे उपलभ्यते। अस्य ब्राह्मणम् ऐतरेयं कौशितकी अथवा सांख्यायनम् एतद् ब्राह्मणद्वयम् उपलभ्यते। अस्य आरण्यकम् ऐतरेयं सांख्यायनं च वर्तते। अस्य ऐतरेय कौशितकी वास्कल इत्युपनिषत्त्रयम्। अस्य वेदस्य स्रौतसूत्रं वर्तते: आश्वलायनं,
सांख्यायनम अर्थात कौशितकी इति। अस्य वेदस्य गृहसूत्रम आश्वलायनम सांख्यायनम इति अर्थात गृहसूत्रद्वयं वर्तते। धर्मसूत्रम अस्य वेदस्य वसिष्ठसूत्रम इति। प्रातिशाख्यं च ऋक् प्रातिशाख्यं वर्तते। एतत् सर्वं भवद्भिः सम्यक् बोध्यं। तत्र अग्निः अग्रणीर्भवति अर्थात देवसेनाम् अग्रे स्वयं नयति। अग्निर्देवानां सेनानीः। अग्निर्मुखं प्रथमो देवतानाम्। अग्निरग्रे प्रथमो देवतानां। स वा एषोऽग्रे देवतानामजायत तस्मादग्निः इत्यादि वचनैः अग्नेः माहात्म्यं प्राथम्यं च विदितं विद्यते। अतः सर्वप्रथमम् अग्निस्तुतिपरकम् अग्निसूक्तं विन्यस्तम्। यतोहि अग्निः पृथ्वीस्थानः वर्तते। अस्मिन् प्रथमे सूक्ते 9 संख्याकाः मन्त्राः सन्ति। एतेषु सर्वेषु मन्त्रेषु गायत्री छन्दः प्रयुक्तम् अस्ति। एतेषां देवता अग्निः वर्तते। ऋषिः वैश्वामित्रो मधुच्छन्दाश्च वर्तते इति बोध्यम्। तत्र अस्य वेदस्य प्रथमः मन्त्रः अस्ति अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम्। अर्थात अस्मिन् मन्त्रे अग्निः स्तुतः वर्तते। कीदृशः अग्निः स्तुतः वर्तते तत्सर्वम् अस्मिन् मन्त्रे प्रतिपादितं वर्तते। इदानीम् अस्य मन्त्रस्य अन्वयं पश्यामः। यज्ञस्य पुरोहितं होतारं ऋत्विजं रत्नधातमम् अग्निं देवम् ईडे। अस्य मन्त्रस्य पदार्थं पश्यामः। अर्थात अस्मिन् मन्त्रे यानि पदानि प्रयुक्तानि सन्ति तेषां पदानाम् इदानीम् अर्थं ज्ञास्यामः। तत्र यज्ञस्य अर्थात यजनकर्मणः, पुरोहितम् अर्थात अभीष्ट संपादकं, होमादि संपादकं, यज्ञ संबंधी पूर्व भागे आहवनीय रूपेण अवस्थितं होतारम ऋत्विजम् अर्थात होत्रिनामकं ऋत्विजम्। अत्र भवन्तः जानन्तु यत् अग्निः देवानां होता वर्तते। उक्तं च वर्तते अग्निर्वै देवानां होता इति। अस्तु, अथवा देवानां ह्वातारम् इति। अयम् अर्थः यास्कमते। रत्नधातमम् अर्थात यागफलरूपाणां रत्नानाम् अतिशयेन धारयितारं पोषयितारं वा अथवा रमणीयधनानां दातृतमम्। देवम् अस्य शब्दस्य अर्थः दानादिगुणयुक्तम् इति। अग्निम् अर्थात अग्निनामकं देवम् ईडे अर्थात स्तौमि अथवा याचामि। अत्र ईडे इति उत्तम पुरुषः, अतः अहमिति कर्ता अध्याहार्यः अर्थात अहम् अग्निम् ईडे। कीदृशम् अग्निम्? यज्ञस्य पुरोहितम् अग्निम् ईडे। पुनः कीदृशम् अग्निम्? होतारं ऋत्विजम् अग्निम् ईडे। ननु पुनः कथम् अग्निम्? रत्नधातमम् अर्थात रत्नधारणकर्तारम् अग्निं देवम् ईडे। एवं अर्थः अत्र पदार्थः बोध्यः। अस्य मन्त्रस्य अर्थः भवति अहं यज्ञस्य पुरोहितम् अर्थात होमाद्यभीष्ट संपादकं। भवन्तः जानन्ति यत् पुरोहितः किं करोति? होमादिकं सकलमपि यज्ञसम्बद्धकार्यं सम्पादयति। यज्ञे देवानां यज्ञे अग्निः अपि सकलमपि तत्कर्म सम्पादयति। अतः अग्निः पुरोहितः इत्युक्तम्। अस्तु, पुरोहितम् इत्यस्य अर्थः होमाद्यभीष्ट संपादकम् अथवा यज्ञ संबंधी पूर्व भागे आहवनीय रूपेण अवस्थितम्। देवानां
होत्रनामकं ऋत्विजम् अथवा ह्वातारम् रत्नानाम् अर्थात रमणीयधनानाम् अतिशयेन धारकं पोषकं दातारं वा देवम् अर्थात यज्ञस्य दातारं दीपयितारं द्योतयितारं वा अग्निं स्तौमि याचामि इति अर्थः। इदानीम् अस्मिन् मन्त्रे केचन शब्दाः समागताः सन्ति, तेषाम् अर्थान् पश्यामः। अग्निः व्याकरणानुसारम् अगिगतौ इति धातोः अङ्गेर्न लोपश्च इत्युडादिसूत्रेण निप्रत्यये कृते अग्निशब्दो व्युत्पद्यते, यस्यार्थो भवति अङ्गति स्वर्गे हविर्नेतुं तत्तद्देवान् प्रति हविः प्रापयितुं गच्छति इत्यग्निः। निरुक्ते यास्कमते अग्रणीर्भवति इत्यग्निः अर्थात अग्रम तिष्ठति सर्वत्र अग्रणी भवति अथवा अग्रम यज्ञेषु प्रणीयते, यज्ञेषु सर्वप्रथमं प्रणीयते, यतोहि एनं विना होमादि कार्यं भवितुं नार्हति। अतः यज्ञ संपादनाय सर्वप्रथमम् आविर्भाव्यते, अतः एष अग्निः। अथवा अंगम नयति सन्नममानः अर्थात यत्र अयम् आश्रयति यत्र अयं निपतति तत्सकलमपि अंगतां नयति अर्थात सकलमपि अग्निसात् करोति, भस्मसात् करोति, अतः अस्य नाम अग्निः इति। स्थौलाष्ठीविमते अक्नोपनो भवति अर्थात न क्नोपयति। क्नुयि शब्दे उन्दे चेति धातुः वर्तते, तस्य ऋजन्तस्य इदं रूपं न क्नोपयति अर्थात न स्नेहयति अपितु विरुक्षीकरोति शुष्कीकरोति इत्यग्निः। शाकपूर्णिमते अग्निशब्दः त्रिधातुजः वर्तते अर्थात त्रिभ्यः धातुभ्यः एकैकं वर्णम् आदाय अयं शब्दः व्युत्पन्नः जातः अस्ति। उक्तञ्च इतात् अक्तात् दग्धाद् वा नीतात् अर्थात ईण्गतौ इत्यस्मात् धातोः अंजु धातोः दह धातोः नी धातोः एतेभ्यः धातुभ्यः अयं शब्दः निर्मितः जातः अस्ति। तत्र कस्मात् धातोः कः वर्णः गृहीतः इत्यस्मिन् विषये तत्रैव निरुक्ते उच्यते स खल्वेतेः अकारम् आदत्ते अर्थात ईण् धातोः अकारम् आदाय। अत्र ईण् धातौ अकारः कुत्र अस्ति इति भवतां मनसि शङ्का स्यात्। अत्र इदं ज्ञातव्यं यत् ईण् धातोः अच् प्रत्यये कृते अयः इति शब्दः निष्पन्नः भवति, तस्मात् अयः इति शब्दात् अकारः गृहीतः। एवमेव अंजु धातोः क्विपि प्रत्यये कृते न लोपे कुत्वादि कार्यज कृते अग् इति रूपं जायते, तस्मात् अग् इति रूपात् गकारम् आदाय। अथवा दह धातोः क्विपि प्रत्यये कृते हकारस्य घकारे भस्भावे जस्त्वादि कार्यज कृते धग इति रूपं जायते, तस्मात् धग इति रूपात् गकारम् आदाय। री प्रापणे इत्यस्मात् धातोः नि इत्यंशम् आदाय च अयम् अग्निशब्दः निर्मितः। तदनुसारेण एति च व्यनक्ति च रूपाणि दहति वा देवेभ्यः हविर्नयति तत्तद्देवता सात्कृत हविषे यजमानाय तत्कर्मफलं प्रयच्छति वा इत्यग्निः अर्थात यह एति गच्छति। रूपाणि व्यनक्ति अथवा रूपाणि दहति रूपान्तरितं करोति अथवा यजमानेन दत्तं हविः देवान् प्रति नयति प्रापयति, किंच हविर्दत्तवते यजमानाय तत्कर्मफलं च तस्मै यजमानाय ददाति इत्यग्निः। एवं विधा
व्युत्पत्तिः निरुक्तिर्वा अस्य अग्निशब्दस्य जायते। अर्थात अस्य अग्निशब्दस्य अनेके अर्थाः भवन्ति। अस्मिन् मन्त्रे पुरोहितः इति शब्दः समागतः। पुरस् इत्युपपदे दुधाय धारण पोषणयोः इत्यस्मात् धातोः, अर्थात धा धातोः अक्त प्रत्यये अयं पुरोहित शब्दः व्युत्पद्यते। धा धातोः दधातिर्हि इति सूत्रेण हि इत्यादेशः जायते इति ज्ञातमेव स्यात् भवद्भिः। अस्य निर्वचनं भवति पुरतो निधानात् पुरस्करणाद् वा पुरोहितः, अर्थात राजानः शान्तिक पौष्टिकाभिचारिकेषु सर्वेष्वपि कर्मसु एनं पुरः अर्थात अग्रे दधति धारयन्ति वा इति पुरोहितः, अर्थात अग्रे यः धार्यते, अग्रे यः संस्थाप्यते स पुरोहितः भवति इति तात्पर्यम्। देवः अयं शब्दः दिव् धातोः निष्पद्यते। तत्र दिवु क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मद स्वप्न कांति गतिषु अयं धातुः वर्तते। अस्मात् धातोः अच प्रत्यये देव शब्दस्य व्युत्पत्तिः भवति। अस्य निर्वचनं भवति दानात् दीपनात् द्योतनाद् वा द्युस्थानो भवतीति वा, अर्थात ददाति यज्ञं यज्ञफलम् ऐश्वर्याणि वा यः ददाति सः देवः, अथवा यः दीपयति तेजोमयत्वात् प्रकाशयति द्योतयति इति देवः। रत्नधातमः रमणीयानि धनानि रत्नानि उच्यन्ते। तानि रत्नानि दधाति धारयति ददाति वा इति रत्नधाः, अर्थात रत्नधाता रत्नदाता रत्नधारयिता वा। अतिशयेन रत्नधाः रत्नधातमः, यथातिशयेन प्रियः प्रियतमः, अतिशयेन महान् महत्तमः, तथैव अत्रापि अतिशयेन रत्नधा रत्नधातमः तं रत्नधातमम् अग्निम् ईडे स्तौमि याचामि वा इत्यर्थः। ऋत्विक् शब्दः अत्र समागतः। अत्र ऋतौ उपपदे यज् धातुः क्विन् प्रत्ययः निपातनात् भवति, तेन अयं ऋत्विक् शब्दः साधुः भवति। अस्य अर्थः ईरणः, अर्थात संस्तुतीनाम् ईरयिता, संस्तुतिप्रवर्तकः ऋत्विक् कथ्यते। अथवा ऋग्यष्टा, ऋग्भिः यागकारी यः भवति सः ऋत्विक् कथ्यते। अथवा ऋतुयाजी, ऋतौ कालविशेषे यजनशीलः याजनशीलो वा ऋत्विक् इति कथ्यते। यज्ञः अत्र यज् देवपूजा संगतिकरणदानेषु इत्यस्मात् धातुः यज् याच यत् बिच्छ प्रच्छ रक्षो नङ् इति सूत्रेण नङ् प्रत्ययः भवति। तेन अयं यज्ञ शब्दः व्युत्पन्नो भवति। तदनुसारं यजनं यज्ञः, अथवा यत्र याच्यते, अर्थात यत्र लोकैः यजमानः अन्नादिकं याच्यते, यजमानेन देवः वृष्ट्यादिकं याच्यते, देवेन यजमानः हविरादिकं याच्यते, स यज्ञः भवति। अथवा यजुर्भिः उन्नो भवति, क्लिन्नो भवति, ओतप्रोतो भवति इति यज्ञः, अथवा बहुकृष्णाजिनो भवति इत्येवं रूपेण अनेकधा व्युत्पत्तिः अस्य क्रियते। अत्र ध्यातव्यम् ईडे इत्यस्य स्थाने ईले इति बहुव्रीचाध्येतृ संप्रदाय प्राप्तः वर्णः वर्तते, अर्थात डकारस्य स्थाने लकारः जातः वर्तते इति बोध्यम्। अयं विलक्षणः लकारकल्पः वर्णः जातः वर्तते इति बोध्यम्। एतद्विषये इदं वचनं ध्यातव्यम्। अज मध्यस्थ डकारस्य लकारं बहुव्रीचा जगुः, अज मध्यस्थ ढकारस्य हकारं वै यथाक्रमम् इति, अर्थात डकारस्य ढकारस्य स्थाने क्रमशः एतौ वर्णौ भवतः। अनयोः सम्यक् उच्चारणं ऋग्वेदिभिः सम्यक् क्रियते। अस्मिन् मन्त्रे समागतानां पदानाम् अर्थान् पश्यन्तु।
पूर्वेभिः अर्थात पुरातनैः भृग्वंगिरः प्रभृतिभिः ऋषिभिः मंत्रद्रष्ट्रादिभिः अथवा मंत्रद्रष्टृभिः ईड्यः अर्थात स्तुत्यः पूज्यो वा न केवलं पुरातनैः एव ऋषिभिः पूज्यः नूतनैः अर्थात इदानीन्तनैः ऋषिकल्पैः विद्वद्भिः अस्माभिर्वा उत इत्यर्थः अपि अर्थात अस्माभिः अपि यः स्तुत्यः वर्तते सः स्तुतः पूजितो वा सन् अग्निः अग्निनामको देवः इह अर्थात अस्मिन् यज्ञे अस्मिन् यज्ञस्थले वा देवान् अर्थात हविर्भुजः हविर्भोजिनो वा आवक्षति आवहतु आवहेत् वा इति। तदनुसारम् अस्य मन्त्रस्य अर्थः भवति अस्माकं पूर्वजैः ऋषिभिः आधुनिकैः ऋषिकल्पैः अस्माभिश्च स्तुतः पूजितो वा अग्निः अस्मिन् यज्ञे देवान् आवहतु अर्थात सकलानपि देवान् प्रापयतु आनयतु इति। अस्मिन् मन्त्रे पूर्वेभिः इति पदम् आगतम् अस्ति। अत्र भवन्तः जानन्तु यत् तृतीया बहुवचनान्तम् इदं पदं वर्तते। लोके तृतीया बहुवचने पूर्वैः इति रूपं भवति यतोहि एकं सूत्रम् अस्ति अतो भिस ऐस्। तदनुसारम् अदन्तात् अंगात् परस्य भिसः स्थाने ऐषादेशो जायते तेन पूर्वैः रामैः बालकैः एवं विधं रूपं भवति। किन्तु वेदे बहुलं छन्दसि इत्येकं सूत्रम् अस्ति। तदनुरोधेन भिसः स्थाने ऐषादेशः विकल्प्यते। अतः ऐषादेशाभावपक्षे पूर्वेभिः कर्णेभिः इत्येवं रूपं जायते। वक्षति वह धातोः लोड् अर्थे अर्थात यस्मिन् अर्थे लोट् लकारः भवति तस्मिन्नेव अर्थे लिट् लकारः जातः वर्तते। लिट् लकारे सति वक्ष्यति इति रूपं भवति अर्थात मध्ये यकारः वर्तते किन्तु अत्र यकारः न दृश्यते। अतः अत्र छान्दसत्वात् प्रत्ययगत यकार लोपः बोध्यः। यतोहि वेदे दृष्टानुविधि भवति इति भवद्भिः ज्ञातमेव स्यात्। अतः लिट् लकारस्य इदं रूपं बोध्यम् अथवा लेट् लकारस्य इदं रूपम् अस्ति वक्षति इति। लेट् लकारः लिङ्गर्थे भवति। तत्र सिप् बहुलं लेट् इति सूत्रेण सिप् प्रत्ययः लेटो डाटो इति सूत्रेण अडागमश्च जायते तेन वक्षति इति रूपं साधुत्वं प्राप्नोति यस्य अर्थः भवति वहेत् अर्थात आवहेत् इति। इदानीं तृतीयो मंत्रः वर्तते अग्निना रैमश्नवत् पोषमेव दिवे दिवे यशसं वीरवत्तमम् अर्थात अग्निना यजमानः रयिं धनम् उत्तरोत्तरं वृद्धियुक्तं यशोयुक्तं धनं प्राप्नोति इति भावः अस्मिन् मन्त्रे प्रकाशितो वर्तते। इदानीम् अस्य अन्वयं पश्यन्तु। अग्निना दिवे दिवे पोषं यशसं वीरवत्तमं रयिम् अश्नवत् इति। एतेषां मन्त्रघटकपदानाम् अर्थान् पश्यन्तु। अग्निना तृतीयान्तं रूपम् अर्थात योऽयं होत्रादिना स्तुत्यः अग्निः वर्तते तेन निमित्तभूतेन अग्निना यजमानः दिवे दिवे अर्थात प्रतिदिनं प्रत्यहं पोषमेव अर्थात पुष्यमाणतया वर्धमानमेव समेधमानमेव न तु कदाचिदपि क्षीयमाणं यशसं यशसं अर्थात दानादिना यशोयुक्तं वीरवत्तमम् अर्थात अतिशयेन पुत्र भृत्यादि वीर पुरुष समन्वितं रयिम् अर्थात धनम् अश्नवत् अर्थात प्राप्नोति यजमानः अग्निना धनं प्राप्नोति इति। इत्थम् अस्य मन्त्रस्य अर्थो भवति
स्तुतेन अग्निना यजमानः प्रतिदिनं सदा वर्धमानमेव, अर्थात वृद्धिं प्राप्नुवद् एव, वृद्धियुक्तम् एव, उत्तरोत्तरं समेधमानम् एव, यशोयुक्तम्, अतिशयेन सुतभृत्यादि वीरपुरुषोपेतञ्च धनं प्राप्नोति इति। अस्मिन् मंत्रे यशस्सम् इति पदम् आगतम् अस्ति। भवन्तः जानन्ति यत् यशः यशसि यशांसि इति रूपं भवति, यशस्सम् इति रूपं कुत्रत्यं? तर्हि अत्र भवन्तः जानन्तु यत् यशः अस्ति अस्य इत्यर्थे अर्ष आदिभ्यो अच् इति सूत्रेण मत्वर्थीयः अच् प्रत्ययः जातः अस्ति। अतः यशस्स इति अकारान्तम् इदं प्रातिपदिकं जातम्। तस्यैव रूपं द्वितीयैकवचने रूपं यशस्सम् इति, अर्थात यशोयुक्तं, यशः समन्वितम् इति भावः अस्य मंत्रस्य। एवमेव अस्मिन् मंत्रे अश्नवत् इति पदम् आगतम् अस्ति। अत्र अश् धातोः लेटि तीपि इतश्च लोपः इति कारलोपे लेटो डाटो इतडागमे च सति अश्नवत् इति रूपं निष्पद्यते। अर्थात अश्नवत् इत्यस्य अर्थः प्राप्नोति, प्राप्नुयात् इति वा। इत्थम् अस्मिन् पाठे भवन्तः ऋग्वेदस्य परिचयं मन्त्रत्रयव्याख्यानं च ज्ञातवन्तः। तत्र प्रथमे मन्त्रे होत्रादिना पुरोहितः यज्ञस्य होता ऋत्विक् रत्नधातमः अग्निर्देवः स्तुतो याचितो वा वर्तते। द्वितीयमन्त्रे पूर्वजैः नूतनैश्च ईड्यः अग्निः इह यज्ञे देवान् आवहतु आनयतु इति प्रार्थना कृता वर्तते। तृतीयमन्त्रे स्तोता अग्निद्वारा प्रतिदिनं समेधमानं यशोयुक्तं कीर्तियुक्तं अतिशयेन पुत्रादिवीर पुरुषयुक्तं च धनम् अवाप्नोति, प्राप्नोति, लभते इत्यादिकं प्रतिपादितं विद्यते। तदेतत् सर्वं पुनः पुनः स्मरणीयं, सम्यक् अभ्यसनीयं, विज्ञातव्यं च। अवशिष्टा मंत्राः अग्रिमे पाठे पठिष्यन्ते। तावद् अलमिह। धन्यवादः।